मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। असाध्यसाधकस्वामिन् असाध्यं तव किं वद रामदूतकृपासिन्धो मत्कार्यं साधज प्रभो। ॐ यस्ते मन्यो विधद्वज्रसादिकसह ओजः पुष्यति विश्वमानुषकु साह्यावता सवार्यं त्वजा आयुजा सहस्कृतेन सहसा सहस्वता मञ्जुरिन्द्रो मञ्जुरेवासदेवो मञ्जुरोहोता वरुणो जातवेदाः मञ्जुं विष ईलते बारुशीर्याः पाहिनो मञ्जो तपसा सुदोषाः अभीहि मञ्जो तपसस्तवीजां तपसा युजा विजहि शत्रूणु अभित्रः वृत्रः दस्युः च विश्वापसूनिजाभरात्पन्नः तं हि मन्यो अभिभूत्योजास्वजम्भूर्भामो अभिमातिशाः विश्वचरुषु निस्सहुरिस्सः आवानस्मा स्वजः पृतनासु धेहि अभागः सन्नपपरे एतो अस्मितभक्रत्वात् विषस्य प्रचेतः तन्त्वा मञ्जो अक्रतुर्जिहीलाहं स्वातनोर्बलतेजायमेहि अजन्ते अस्म्युपवेह्यर्वाङ् प्रतीचीनः सहुरे विश्वधाजः मञ्जो वज्रिन्नभिमामाववृत्स्रहना वदस्योन्नृतबोऽध्यापेः अभिप्रेहि दक्षिणतो भवा मेधा वृत्राणि जङ्घना बभूरि जुहोबिते धरुणं मध्वो अग्रमुभा उपांशु पृथमापि भावा त्वजा मञ्जो सरथमारुजन्तो हर्षबाणासो धृषतामरुत्वः दिग्मेशबाजुधा संशिशाना अभिप्रजन्तु नरो अग्निरूपाः अग्निरिविमञ्जोत्विषितिस्सहस्वसेनानीर्नः सहुरे हुत एधि हत्वा च शत्रून्विभजस्व वेद ओजोऽभिमानो विमृधो नुदस्व सहस्वमञ्जो अभिमातिमस्वेरुजन् मृडन् प्रमृडन् प्रेहि शत्रूणु उग्रन्ते पाजो नन्वारुरुध्रे वशीवशन्नजस एकझत्वम् एको बहूनामसि मन्यवीलितो विषंयुधजे संशिशाधि अकृत्वर्त्वजा आजुजा वयन्त्युमन्तं घोषं विजजाज कृण्महे विजेशकृतीन्द्र इवानवब्रवोऽस्माकं मण्यो अधिपा भवेह प्रियन्ते नाम सहुरे गृणीमसि विद्वातमुत्सं यत आबभूथा आभूत्या सहजा वज्रसाजकसहो बिभर्ष्य विभूत उत्तरं कृत्वा नो मञ्जो सह वेद्येधि महाधनस्य पुरुहूत संसृजी संसृष्टं धनमुभजं समाकृतभस्मभ्यं दत्तां वरुणश्च मञ्जुः भिजं दधाना हृदयेषु शत्रवः पराजिदासो अपनिलजन्तां धन्वनागा धन्वना जिञ्जदेव धन्वना तीव्रा सबदो जदेव धनुशत्रोरपखापं गृह्णाति धन्वना सर्वा प्रदिशो जदेम शान्ता पृथिवी शिवमन्तरिक्षं द्योर्नो देव्यभदण्डो अस्तु स्वादिशः प्रदिश उद्दिशो नापो विश्वतः परिपान्तु सर्वतः शान्तिः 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 आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। सुन्दरे सुन्दरो रामः सुन्दरे सुन्दरी कथा सुन्दरे सुन्दरी सीता सुन्दरे सुन्दरं वनं सुन्दरे सुन्दरं काव्यं सुन्दरे सुन्दरः कपिः सुन्दरे सुन्दरं मन्त्रं सुन्दरे किं न सुन्दरम्। श्री अभयाञ्जनेय स्वामी दशबाहवे नमः लोकपूज्याय नमः जाम्बवत्प्रीतिवर्धनाय नमः सीतासमेता श्रीरामपादसेवा सेवादुरन्धराय नमः। श्री अभयाञ्जनेय स्वामिने नमो नमः। नानाविध परिमलपत्र पुष्पाक्षत आञ्जनेय शरणो श्री आञ्जनेय शरणो
ఆంజనేయ శరణు శ్రీ ఆంజనేయ శరణు ఆంజనేయ పాలయ ఆంజనేయ జయ జయ ఆంజనేయ ఆంజనేయ పాలయ ఆంజనేయ జయ జయ ఆంజనేయ ఆంజనేయ శరణు శ్రీ ఆంజనేయ శరణు ఆంజనేయ శరణు శ్రీ ఆంజనేయ శరణు శ్రీ ఆంజనేయ శరణు శ్రీ ఆంజనేయ శరణు